भगवद्गीते अध्याय हिनैद पुरुषोत्तमयोग वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वत्थं प्राहुरव्ययम् चन्दांसि यस्य पर्णानि यस्तौ वेद सवेदवित् ध्वं प्रसृतास्तस्य शाका गुणप्रवृद्ध विषयप्रवालाः अधश्च मूलान्यनुसन्त कर्मानुबन्धीनि मनुष्यलोके न रूपमस्ये हततोपलभ्यते हान्तो न च सम्प्रतिष्ठा अश्व सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितमे यस्मिन् गता न निवर्तन्ति भूयाः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहार्जितसङ्गदोषा अद्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञैर्गच्छन्त्य मूढाः पदमव्ययन्त न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद् दाम परमम मम ममैव अहं जीवलोके जीवभूतसनातनह मनश्चष्ठानिन्द्रियाणि प्रकृतिस्थानिकर्षते शरीरयदवाप्नोति यच्चाप्युक्रामतीश्वरः गृहीत्वैतानि सय्याति वायुर्गन्धानि वाशयात् श्रोत्रै चक्षुस्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि कुञ्जानो वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदा दित्यगतंते जो जगत्भासयते किलं एचचंद्रमसी चाग्नो तते जो भूतानि धारयाम्यहमोजसा पुष्णामिच्छोषदी सर्वास सोमो भूतवारसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचां मिन्नै चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विपर्तव्य ईश्वर यस्माक्षरमतीतो हम अक्षरादपि चोत्तमः अतोस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्ण संवाद पुरुषोत्तम नाम पंचदशोध्याय श्री कृष्णार्पणमस्तु